अथ रुद्राष्टाध्यायी पाठः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधाम गायत्रे त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्कृष्णिः काकुत्सोचेभिः संयन्तु द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सच्छन्दाः शोचेभिः संयन्तु सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदधे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भेषुभिर्वादिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष्यः सहस्रपात् स भूमिगुं सर्वतस्मृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतवशेषानो जदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषे अभवत् पुनः ततो भिक्वं व्यग्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मात् जज्ञात् सर्वहुतः सम्भृतं प्रकदाज्यं पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्मात् जज्ञात् सर्वहुतरिचः सामानि जज्ञिरे छन्दा गुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मात् स्वा अजायन्त जे केचोभयादतः गावो हर्जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमूरो पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या
आसीदन्तरिक्षगुंशीष्णोर्द्यौः समवर्तत पदव्याम्भो मृदि सह श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्मैध्मः शरद्धविः सप्तास्यासन् परिधयश्रेः सप्त समिधः कृताः देवा यज्ञन्तन्वानान् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्ये रसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न स्वस्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मी च पत्न्यां बहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाण मुम्मयिखाण सर्वलोकं मयिखाण हरि ॐ आशुशिशानो बृहभो न भीमो घना घनः क्षोभणशरिखणी नाम संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयसाकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना जुत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तसद्वं युधो नरैकुहस्तेन वृष्णा सैकुहस्तैः सनिकङ्गे विर्वसे सकुं सृष्टा सयुध इन्द्रो गणेन सकुं सृष्टति सोमपाबाहु सर्जुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारतेन रक्षो हामित्रान् अपबाधमानः प्रभञ्जसेनाः प्रमिळो युधा जयन्नस्माकमेद्य वितारतानां बलविज्ञाय सविरः प्रवीरः सहस्वान्वाजी सहमानग्रह अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोविद गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमज्म प्रमिणन्तमोजसा हिमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाकाट्ययुज्योस्माकगुंसेन अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं सर्धौग्रह्म महामनसां भुवनच्यवानां भोगो देवानां जयतामुदस्तात् उद्धरिखयमघवन्नायुधान्युसत्वनां मामकानां मनागुंसे उद्धृतहन्वाजिनां वाजिनां निद्रधानां जयतां जन्तु भोगाः अस्माकमिन्द्रः समृते कुर्दजे स्वस्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मामु देवा अवता हवेगो अमेकाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दहरसुभोगैरन्धेनामित्रा तमसा सचन्ताम् अवशिष्टा परापतरभ्ये ब्रह्मसगुंसिते गच्छान् मित्रान् प्रव्रज स्वमामीखा कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः
शर्म गच्छतु उग्रावः सन्तु बाहवो नादृश्या यथा सत असौ जासेना मरुतः परेषामभ्येति न ओजसा स्पर्धमाना ताङ्गो हततमसा पप्रते न जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधदग्न्यपतावविहृतं वातजोतोजो अभिरक्षतिर्मना प्रजाः पुपोगपुरुधाभिराजति उदुत्यं जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं धेनापावकचसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्या वद्वर्जु आगतगुं रथेन सूर्यत्वच मध्वाजज्ञगुं समञ्जाते तं प्रज्ञता यम्बेन चित्रं देवानां तं प्रज्ञता पूर्वथा विश्वतेर्मथा ज्येष्ठतातिं परिः कदगुं स्वर्विदं प्रतीचीनं व्रजनन्दो हसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत् कृष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यशशिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्रेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तुखश्च आन इडाभिर्विदते सुसति विश्वानरः सविता देव एतु अभिजथा जुवानो मत्सधानो विश्वं जगदभिविद्वे मनीका जगच्च वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रसेवसे तरणिर्विशदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार जदेदयुक्त हरितः सदस्ताद्रात्रिवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्ते अनन्तमन्यदृशदस्य पाजः कृष्णमन्धरित सम्भरन्ति ब्रह्मासि सूर्यबलादित्यमहासि मास्ते सतो महिमापनस्य ते दादेव महासि सूर्यस्रवस महासि सत्रादेव महासि मन्हादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वशो निजाते जनमान ओजसा प्रतिभागन्नदीधिम् अर्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मृतं च हिरण्येन सवितारतेना देवो जातिभुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यवौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते विवर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसि पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाण्यं वयः सर्वाश्च जातु धान्यो धराचिः पराशुव असौजस्ताम्रो वरुणौ तव भ्रुः सुमङ्गलः जेतेन गुंरुद्राभितो दिक्षुश्रिताः सहस्रशो वैका गुंहेटैमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपाद्रिसन्नद्रिसन्नुदार्जः दृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे यतौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुं च धन्वनस्तमुभयोराग्न्योर्जाम जास्यते हस्तैखवः पराता भगवो वप विजयं धनुः कपर्दिनो विशल्यो
तुल्यो बाणवा उत अने सन्यस्य जायिकवा पुरुष निखङ्गति जाते त्रिमी दुष्टमस्ते बभूवते धनु तयास्मानुस्वतस्तुमक्ष्म्या परिभुज परिते धन्मनो हेतिरस्मान् ऋणुक्तु विश्वतः अथौ जय कुदिस्वारे अस्मन्निधेतम् अवतत धनुष्टगुं सहस्राक्षसते कुते निशीर्षल्यानां मुखा शिवो नः सुमना भव नमस्तायुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानो क्षन्तमुतमानोक्षितम् मानो बधि पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिकः मानस्तोके तनये मान आयुखि मानो गोकुमानो अस्वे खुरीरिकः मानो वीरानुद्रभामिनो वधीरभिखमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पस्नां पतये नमो नमः सस्मिञ्जराय तुकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिने नानां पतये नमो नमो भवश्येते जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय स्तवते वृक्षाणां पतये नमो नमो भुवन्तये वारिष्कृताय औषधीनां पतये नमो नमो मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णाय तया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इमुदिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिगागुंसद्भ्यो मुश्रितां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीकिरे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्यादिनीभ्यो विविधन्तीभ्यश्च वो नमो नमः उगणाभ्यश्रीगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो मध्यो अर्भकेभ्यश्च वो नमो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वलिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च रुद्रकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीडुष्टमाय चेकुमते च नमो हृस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सवृदे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शिभ्याय च नमः ऊर्म्याय च वसुन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्व्याय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिसर्वाय च नमः आसुखेणाय च सुरथाय च नमः शूराय च ववेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो कृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः
आर्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वीध्याय च तप्याय च नमो वेग्याय च विद्युत्याय च नमो वर्ग्याय च वर्ग्याय च नमो वात्याय च रेज्ञाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो रेवधाय च दूरेवधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शस्व्याय च पेन्याय च नमः सिकत्याय च प्रवाजाय च नमः किगुंशिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रवत्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गौरेष्ठाय च नमः शुष्क्याय च हर्त्याय च नमः पागुंसभ्याय च रस्याय च नमो लोप्याय च ओलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमः एकुमद्भ्यो धनुष्कृभ्यश्च वो नमो नमो वः किरीकेभ्यो देवानां हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अंधसस्वदे दरिद्र नीललोहित आसां प्रजानां वेषां पशूनां मा भेर्मान्द्रोमोचन किंचना ममत इमा रुद्राय तवसे कपर्दिने चयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्र शिवा तनोः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणतु परिपेकस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुखवीढवशोकायतनयाय मृड मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभृदागहि विगिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्योपन्तुताः सहस्राणि सहस्रो बाहो तव हेतयः तासामीशानो भगवः पराचीनामुखाकृते असंख्याता सहस्राणि ये रुद्रादिभूम्याम् ते काकुं सहस्रयोजने पदन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि ते काकुं सहस्रयोजने पदन्वानि तन्मसि नीलग्रीवाः स्थितिकण्ठा दिवगुं रुद्रा उपसृताः ते काकुं सहस्रयोजने पदन्वानि तन्मसि नीलग्रीवाः स्थितिकण्ठाः सर्वा अधः क्षमाचराः ते काकुं सहस्रयोजने पदन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः ते काकुं सहस्रयोजने पदन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते काकुं सहस्रयोजने पदन्वानि तन्मसि जे पतां पथिरक्षय ऐलवृता आयुर्युधः ते काकुं सहस्रयोजने पदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति सृकाहस्तानि खङ्गिणः ते काकुं सहस्रयोजने पदन्वानि तन्मसि जेन्नेको विदन्ति पात्रे कूपिपतो जनान्न ते काकुं सहस्रयोजने पदन्वानि तन्मसि जयेतावन्तश्च भूयागुंसस्य दिशो रुद्रावितस्थिरे ते काकुं सहस्रयोजने पदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरिकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिक्मो जस्त्वनो द्वेषितमेकाञ्जं वेदद्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे काम्पातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिक्मो जस्त्वनो द्वेषितमेकाञ्जं वेदद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां ये कामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिक्मो जस्त्वनो द्वेषितमेकाञ्जं वेदद्मः ॐ स्वः ॐ भुवः ॐ भूः हरि ॐ मावयगुं सोमव्रते तव मनस्तनोको विभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रस्राविकया तञ्जुखस्वस्वाहिकते रुद्रभाग आकुस्ते पशुः अवरुद्रम
मजवदेवं त्र्यम्बकं जतानो वस्य संस्करद्यताना श्रेयसंस्करद्यतानो व्यवसाययात भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजं सुखं मेघाय मेष्ये त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोति अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोत्रिः त्रायुकं जमदग्नेः कश्यपस्य त्रायुकं जदेवे कुत्र्यायुकं तन्नो अस्तु त्रायुकं शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि पुंसि निवर्जयाम्यायुखे नाद्याय प्रजननाय रायस्पोकाय सुप्रजास्वाय सुवीर्याय हरि ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सा संवाश्चाभियुग्वाच विक्षिपः स्वाहा अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानमन्युना महादेवमन्तः परिशब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः शिङ्गीनिकोश्याभ्याम् उग्रल्लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्वमहादेवस्य जकिच्छर्वस्य वनुष्ठुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा पियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोकानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृते स्वाहा प्रायश्चित्ते स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः गुं स्वाहा हरि ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ददनेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे ददनेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भच्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे
बर्हिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जगनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जगनेन कल्पन्ताम् ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जगनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेम च मे धृतिश्च मे विश्वं च मे महश्च मे समिति च मे ज्ञातं च मे सूच मे प्रसूच मे क्षीरं च मे लयश्च मे जगनेन कल्पन्ताम् शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे जगनेन कल्पन्ताम् ऊर्ग च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे शक्तिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे जगनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे शुच मे जगनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुगं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे क्लिप्तं च मे क्लितिश्च मे मतिश्च मे सुमतिश्च मे जगनेन कल्पन्ताम् ब्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जगनेन कल्पन्ताम् अस्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जगनेन कल्पन्ताम् अग्निश्च मे आपश्च मे वीरुधश्च गधयश्च मे कृष्णपश्चाश्च मे कृष्णपश्चाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे विद्भिश्च मे भूतं च मे भूतिश्च मे जगनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे रथश्च म एमश्च म इत्या च मे गतिश्च मे जगनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूका च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जगनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे दाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जगनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समा च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जगनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च म उपागुंसुश्च मे अनर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जगनेन कल्पन्ताम् आग्रहणश्च मे वैश्वदेवश्च मे मरुश्च मे वैश्वानरश्च महेन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्निवतश्च मे हारियोजनश्च मे जगनेन कल्पन्ताम् सृजश्च मे तमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिघवणे च मे भूतभृच्च म आदवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जगनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कच्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः सखरयो दिशश्च मे जगनेन कल्पन्ताम् वृतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशीपे बृहद्रथन्तरे च मे जगनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश
एकादशतमे त्रयोदशतमे त्रयोदशतमे पञ्चदशतमे पञ्चदशतमे सप्तदशतमे सप्तदशतमे नवदशतमे नवदशतम एकविंशतितम एकविंशतितमे त्रयोविंशतितमे त्रयोविंशतितमे पञ्चविंशतितमे पञ्चविंशतितमे सप्तविंशतितमे सप्तविंशतितमे नवविंशतितमे नवविंशतितम एकत्रिंशत्तम एकत्रिंशत्तमे त्र्यत्रिंशत्तमे जनेन कल्पन्ताम् चतस्रतमे षोडशमे षोडशमे द्वादशतमे द्वादशतमे षोडशतमे षोडशतमे विंशतितमे विंशतितमे चतुर्विंशतितमे चतुर्विंशतितमे अष्टाविंशतितमे अष्टाविंशतितमे द्वात्रिंशत्तमे द्वात्रिंशत्तमे खत्रिंशत्तमे खत्रिंशत्तमे चत्वारिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे जनेन कल्पन्ताम् त्र्यविशमे त्र्यविशमे द्वितीयवाचमे द्वितीयोहिचमे पञ्चाविशमे पञ्चाविशमे त्रिवसाचमे त्रिवसाचमे तुर्जवाचमे तुर्जोहिचमे जनेन कल्पन्ताम् पष्टवाचमे पष्टोहिचमक्षाचमे वसाचमरिकवचमे बेहचमे नड्वाचमे धेनुश्चमे जनेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा अर्पतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्ते राण्मित्राय जन्तासि जमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां कुशलयज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्षसाम च बृहच्च रथन्तरं च स्वरदेवा अगन्मामृता अभूम प्रजापते प्रजा अभूम वेत् स्वाहा हरि ओम मारिचं वाचं प्रपदे मनोजजो प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नक्षत्रया भुवदोदे सदा वृतः सकाकया सचिष्टया वृता कस्वा सत्यो मदानामगुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसो अवेगुणः सखीनामविता चरित्रिणां सतं भवास्योतिभिः कया त्वन्न ऊत्याभिकृनन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवर्गतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिनीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणा रातहव्या सन्न इन्द्रा पूगणा वाजसातौ समिन्द्रा सोमा सुविताय संयोः सन्नो देवी रविषय आपो भवन्तु पीतये संयोरविस्रवन्तु नः स्योना पृथिवीनो भवानिक्षरा निवेशनि जच्छानः सर्वसम्रथाः आपो हिष्टामयो भुवस्थान ऊर्जे दधातनः महेरणाय चक्षसे जो वः शिवतमो रसस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथाचनः यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रगुहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रगुहमा जोक्ते सन्दृशिजीभ्या संयोक्ते सन्दृशिजीभ्या सम्मा
नमस्ते हरसे सूचिके नमस्ते अस्पर्शिके अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आपोऽकदयः सन्तु दुर्मित्यास्तस्मै सन्तु जोस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुदेव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं बभ्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरि ओम मा स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पयो गदेको पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिशः सन्तु मह्यम् ओम विष्णोरराटमसि विष्णोः स्नप्तेस्तो विष्णोः शूरसि विष्णो ध्रुवोसि वैष्णवसि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते सुहृद्रूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम शिवो नामासि स्वदिते पिता नमस्ते अस्तु मामाहि पुंसि निवर्तयाम्यायुके नाद्याय प्रजननाय राय स्पोकाय सुप्रजास्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रं तन्न आसुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदाना गुंग्रसो यस्सां सर्वेखा मे वै न मे तद्वेदाना गुंग्रसेना विकिञ्चते ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट सुशान्तिर्भवतु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव सीता परमेश्वर।